श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीगुरुभ्यो नमः। हरिः ओम्। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम्। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम्। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम्। विश्वं नारायणं देवमक्षरं परमं प्रभुम्। विश्वं नारायणं देवमक्षरं परमं प्रभुम्। विश्वं नारायणं देवमक्षरं परमं प्रभुम्। विश्वतः परमं नित्यं विश्वं नारायणगं हरिम्। विश्वतः परमं नित्यं विश्वं नारायणगं हरिम्। विश्वतः परमं नित्यं विश्वं नारायणगं हरिम्। विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति। विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति। विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति। पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतम्। पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतम्। पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतम्। नारायणं महाज्ञेयं विश्वात्मानं परायणम्। नारायणं महाज्ञेयं विश्वात्मानं परायणम्। नारायणं महाज्ञेयं विश्वात्मानं परायणम्। नारायणपरं ब्रह्म तत्त्वं नारायणः परः। नारायणपरं ब्रह्म तत्त्वं नारायणः परः। नारायणपरं ब्रह्म तत्त्वं नारायणः परः। नारायणपरो ज्योतिरात्मा नारायणः परः। नारायणपरो ज्योतिरात्मा नारायणः परः। नारायणपरो ज्योतिरात्मा नारायणः परः। यच्च किञ्चिज्जगत्यस्मिन् दृश्यते श्रूयतेऽपि वा। यच्च किञ्चिज्जगत्यस्मिन् दृश्यते श्रूयतेऽपि वा। यच्च किञ्चिज्जगत्यस्मिन् दृश्यते श्रूयतेऽपि वा। अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः। अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः। अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः। अनन्तमव्ययं कविगं समुद्रेऽन्तं विश्वशम्भुवम्। अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम्। अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम्। पद्मकोशप्रतीकाशगं हृदयं चाप्यधोमुखम्। पद्मकोशप्रतीकाशगं हृदयं चाप्यधोमुखम्। पद्मकोशप्रतीकाशगं हृदयं चाप्यधोमुखम्। अधो निष्ट्यावितस्यां तु नाभ्यामुपरि तिष्ठति। अधो निष्ट्यावितस्यां तु नाभ्यामुपरि तिष्ठति। अधो निष्ट्यावितस्यां तु नाभ्यामुपरि तिष्ठति। हृदयं तद्विजानीयाद्विश्वस्यायतनं महत्। हृदयं तद्विजानीयाद्विश्वस्यायतनं महत्। हृदयं तद्विजानीयाद्विश्वस्यायतनं महत्। सन्ततगं शिराभिस्तुलम्बत्याकोशसन्निभम्। सन्ततगं शिराभिस्तुलम्बत्याकोशसन्निभम्। सन्ततगं शिराभिस्तुलम्बत्याकोशसन्निभम्। तस्यान्ते सुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्। तस्यान्ते सुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्। तस्यान्ते सुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्। तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः। तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः। तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः।
सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः सन्तापयति स्वं देहमापादतलमस्तकम् सन्तापयति स्वं देहमापादतलमस्तकम् सन्तापयति स्वं देहमापादतलमस्तकम् तस्य मध्ये वह्निशिखा अनीयो ऊर्ध्वा व्यवस्थितः तस्य मध्ये वह्निशिखा अनीयो ऊर्ध्वा व्यवस्थितः तस्य मध्ये वह्निशिखा अनीयो ऊर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखेव भास्वरा नीलतो यदमध्यस्था विद्युल्लेखेव भास्वरा नीलतो यदमध्यस्था विद्युल्लेखेव भास्वरा नीवारशूकवत्तन्वी पीताभा स्यात्तनोपमा नीवारशोकवत्तन्वी पीताभा स्यात्तनोपमा नीवारशोकवत्तन्वी पीताभा स्यात्तनोपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः तस्या शिखाया मध्ये परमात्मा व्यवस्थितः तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवः सेन्द्रः सोऽक्षरः परमस्वराट् स ब्रह्मा स शिवः सेन्द्रः सोऽक्षरः परमस्वराट् स ब्रह्मा स शिवः सेन्द्रः सोऽक्षरः परमस्वराट् ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गळम् ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गळम् ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गळम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमः ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमः ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि ॐ नारायणाय विद्महे वासुदेवाय धीमहि ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् तन्नो विष्णुः प्रचोदयात् तन्नो विष्णुः प्रचोदयात् हरिः ॐ हरिः ॐ हरिः ॐ